ओम गणानात्वा गणपतिं हवामहे कविं कवीनामुपमश्रावस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिः सीदसादानं निशसीरगणपते गणेशत्वामाहर्विप्रातमं कवीनां हरते त्वत्प्रीयते किञ्चराले महाभक्तं राघवं चित्रवच्चां प्रणो देवी सरस्वती वाजेभिर्वाजिनीमती धीरामामित्रियावतु श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् नमाग्नेवचो हवेश्वस्तु वयं त्वेन्धानास्तल्वं पुषेम मह्यं नन्दां प्रतिशस्त्रस्कस्त्वयाध्यक्षे प्रदानादेव ममा देवावे हवेशं सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुलोकमस्तु मह्यं वातं भवतां कामे अस्मिन् मयि देवाद्रवीणमायान्तां मय्याशीनस्तु मयि देवहूतिः दैव्याहोदारावनिषन्नपूर्वे निष्ठास्याम तन्वा स्वीराः मह्यं यजन्तमयानि हत्याकोति सत्यावनाशो मे अस्तु येन मानिकां कथमच्चनाहं विश्वे देवासो अधिरोचतानः देवी ईश्वरवे ऋणः विश्वे देवासरे हवीरयुद्धं नाहास्महे प्रजया मातनो धर्माराधामद्विषते सोमराजम् आग्ने वन्यं प्रातितत्परे शान्तब्दो गोपाः परिपाहिनस्मम् प्रत्यञ्चो यन्तुलगतः पुनस्ते देवैषा आदित्यं प्रबुधाग्ने शिरो दादाधार्पणा भवानस्य स्मृतिर्देवस्त्रातारामभिमातिशाहम् इमै यज्ञमश्विनो भागस्मृतिर्देवाः पाआतेजामानं यज्ञात् रुद्रजानो महिषशर्मायं तस्मिन्नवे बहुतं पुरुक्षुः सनः प्रजाहि हरिष्वमलयेन्द्रमानो रीरिशोमापरागाः येन समन्नाभते भावन्तिग्राग्निव्यापवाबाधामहेतान् वसावो रुद्रादित्या उपरिस्पृशन् मोक्षं चेत्तारणधिरागमकरन् अर्वाञ्चन्द्राभूतो हवामहे योगोजुद्यादिदश्वदिद्यः इवन्नो यज्ञं वे हवेशोषस्वास्मकदुर्मो हरिवो वेदिनं देवाराधनं कृत्वा शब्दभाह्याभ्यन्तरशुचिः पुण्डरीकाक्षाय नमः आचम्या ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः श्रीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः उच्चस्तन्तु भूतपिशाचाः ये भूमिधारकाः एकेषामवरोधेन भगवन्तसमारभे ओम भोज्यो देव समृतं ब्रह्मभूर्भुवस्वरो मम यजमानस्य उपात्ता समस्तदुर्गक्षेत्रा श्रीपरमेश्वरं दिश्य श्रीपरमेश्वरप्रीत्यर्थं श्राभ्यां शिवेशोभने मुहूर्ते श्रीमहाशिवरात्र्या प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवाक्ये श्रीधराकल्पे वैवस्वतमन्वन्ते तदीये प्रथमवाक्ये जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलमहाक्षेत्रे कृष्णाराजयोः मध्यप्रदेशे
स्वस्ति श्री क्रोधिनाम संवत्सरे दक्षिणायने वर्ष ऋतौ श्रावण मासे कृष्णपक्षे चतुर्दश्यां तिथौ वासरः वासरस्तु भानुवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायां शुभतिथौ श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थम् अस्य यजमानस्य अश्वसगोत्रोद्भवस्य वेङ्कटसुब्बरामय्य नामधेयस्य धर्मपत्नी समेतस्य सत्यवती वासवी नामधेयवत्याः सहकुटुम्बानां यजमानस्य ज्येष्ठपुत्रिका कीर्तिकैवल्या नामधेयवत्याः कनिष्ठपुत्रिका काव्यवासुकी नामधेयवत्याः सहकुटुम्बानां यजमानस्य मातुः वरलक्ष्मी नामधेयवत्याः सर्वेषाम् आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं तथा आत्रेयसुगोत्रोद्भवस्य पूर्वाभाद्रा नक्षत्रे कुम्भराशौ जातस्य हरिकृष्णनामधेयस्य धर्मपत्नी समेतस्य उत्तराभाद्रा नक्षत्रे मीनराशौ जातस्य पूर्णललिता नामधेयवत्याः सहकुटुम्बानां यजमानस्य ज्येष्ठपुत्रः उत्तराषाढा नक्षत्रे मकरराशौ जातस्य सुहास कार्तिक नामधेयस्य यजमानस्य कनिष्ठपुत्रः रेवती नक्षत्रे मीनराशौ जातस्य सुहित कार्तिक नामधेयस्य यजमानस्य मातुः पूर्वाषाढा नक्षत्रे धनुर्राशौ जातस्य नन्द्याल सरोजा नामधेयवत्याः सहकुटुम्बानां तथा गार्गेयसुगोत्रोद्भवस्य सुब्रह्मण्यं नामधेयस्य धर्मपत्नी समेतस्य विजया नामधेयवत्याः सहकुटुम्बानां सुकुमार अनुराग नामधेयस्य स्वाति नामधेयवत्याः सुब्रह्मण्य शर्मा नामधेयस्य रामकृष्ण शर्मा नामधेयस्य सहकुटुम्बानां तथा कौशिकसगोत्रोद्भवस्य कृष्णचैतन्य नामधेयस्य धर्मपत्नी समेतस्य वासुकी मानसा नामधेयवत्याः सहकुटुम्बानां मीनाक्षी नारायणी नामधेयवत्याः मारुति नारायण नामधेयस्य सहकुटुम्बानां तथा कौण्डिन्यसगोत्रोद्भवस्य आदित्य नामधेयस्य धर्मपत्नी समेतस्य साई लिखिता नामधेयवत्याः तथा भारद्वाजसगोत्रोद्भवस्य साई शुष्का नामधेयस्य धर्मपत्नी समेतस्य हारिका नामधेयवत्याः अथर्व भार्गव नामधेयस्य यजमानस्य मातुः राधिका नामधेयवत्याः सहकुटुम्बानां तथा कौण्डिन्यसगोत्रोद्भवस्य रामकृष्ण शर्मा नामधेयस्य सहकुटुम्बानां तथा श्रीवत्सगोत्रोद्भवस्य वेङ्कटसुब्रह्मण्यं नामधेयस्य धर्मपत्नी समेतस्य सत्यनारायण सेतुबाई नामधेयवत्याः सहकुटुम्बानां बालकामेश्वर नवीनकुमार शर्मा नामधेयस्य सहकुटुम्बानां तथा काश्यपसगोत्रोद्भवस्य रामबाबु शर्मा नामधेयस्य धर्मपत्नी समेतस्य नागमणी नामधेयवत्याः सहकुटुम्बानां तथा विद्यालये सर्वेषाम् अध्यापकानां सर्वेषां सिद्धदीनां सर्वेषां छात्राणां सर्वेषां पालकमण्डलाध्यक्षाणां आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थं धन धान्य वस्त्र रत्न कांचन विद्याभरणादि विरक्षित सकल भोगानुभवसिद्ध्यर्थं श्रुति स्मृति प्राणात्मवर्गार्थं यजमानस्य जन्म राशिवशात् नाम राशिवशात् जन्म नक्षत्रवशात् नाम नक्षत्रवशात् जन्म लग्नवशात् नाम लग्नवशात् जन्मांशवशात् नामांशवशात् महादशा अंतर्दशा अंतरांतर्दशा सूक्ष्मदशा ग्राणदशावशात् षड्बल वेधवशात् गोचार वेधवशात् वामवेधवशात् त्रिविध शास्त्रोक्त वेधवशात् कालचक्रवशात् सर्वतोभद्रचक्रवशात् ये ग्रहाः अरिष्टस्थानेषु स्थिताः ते स्थैः क्रियमाण करिष्यमाण सूचित भावित दुष्टानिष्टपरिहारद्वारा क्षिप्रमेव आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं ये ग्रहाः शुभस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त आनुकूल्यताफलसिद्ध्यर्थं श्रीशैले श्री भ्रमराम्बा समेत मल्लिकार्जुन स्वामी संपूर्ण अनुग्रहयोग्यतासिद्ध्यर्थं तथा श्रीदेवी वेद विद्यालये प्रतिदिन वेद संपूर्ण सफलाप्त्यर्थं यजमानस्य उत्तरोत्तराभिवृद्धिसिद्ध्यर्थं श्री भवानी शंकर देवता उद्दिश्य
श्री भवानी शंकर देवता प्रीत्यर्थम श्री भ्रमरांबा समेत मल्लिकार्जुन स्वामी स्थाने श्री भवानी शंकर पूजा करिष्ये। मास शिवरात्रि महोत्सवे प्रदोषकाल समये महान्यास पूर्वक एकवार रुद्राभिषेचनं करिष्ये। अथातो पंचांग रुद्राणाम् ओंकार मंत्र संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। नमस्ते देव देवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ओम भूर्भुवः स्वाहा ओम नमस्ते रुद्रमन्यवतोतैषवे नमः। नमस्ते अस्तु धन्वने भावभ्यां दते नमः। शिवतमाशिवं बभूवते नमः। शिवाशरद्याय नमतयानां प्रभया। नमो भगवते रुद्राय नमो पूर्वांगरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ओम भूर्भुवः स्वाहा ओम रुद्रपतये नमः। निधनलाण्डिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। स्वर्णाय नमः। स्वर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। पदलिङ्गाय नमः। शिवलिङ्गाय नमः। शिवलिङ्गाय नमः। शिवलिङ्गाय नमः। आत्मलिङ्गाय नमः। आत्मलिङ्गाय नमः। मंत्रं पवित्रम्। ओम नमो भगवते रुद्राय नमो दक्षिणांगरुद्राय नमः। शांतं जगन्नाथं लोकानुभाकारं शिवाय नमो नमः। ओम भूर्भुवः स्वाहा ओम शिव वर्णं वनस्पतेरिवाभिनश्येयतागं रयिः सततां नश्यति मतिः। ओम नमो भगवते रुद्राय शिवों पश्चिमांगरुद्राय नमः। अहं वृषभो यस्यवासुके कण्ठभोजनं कामेशक्तिधरं वन्दे मकाराय नमो नमः। ओम भूर्भुवः स्वाहा ओम वां प्राणानां ग्रन्थसुत्रोमाविशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे पाहि। ओम नमो भगवते रुद्राय वां ओम उत्तरांगरुद्राय नमः। यत्र कुत्रस्थितं देवं सर्वव्यापिनमीश्वरं ययैकं भोजे नित्ययकाराय नमो नमः। ओम भूर्भुवः स्वाहा ओम यं यो रुद्रो यो अप्सियो श्रीशियो रुद्रो विश्वाभवनार्वेश तस्मै रुद्राय नमोऽस्तु। ओम नमो भगवते रुद्राय यं ओम ऊर्ध्वांगरुद्राय नमः। ओम नं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवत्सराभितरिष्टकनकप्रस्पर्ध्यते जोमयम् गम्भीरध्वनिसामवेदनयज्ञामराधनं सुन्दरम् अर्धेन्द्युत्तिलोलपिङ्गलजटाभारप्रबद्धोदकम् वन्दे सिद्धसुरासुरेन्द्रमितं पूर्वमुखं शूलिनः। ओम नमो भगवते रुद्राय नमो पूर्वमुखाय नमः। ओम नमः घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्रयोगेभ्यः। भ्रमराञ्जनद्युतिविधं व्यावृत्तमित्येक्षणम् कर्णोद्भासितभोगिमस्तकमणिप्रोद्भिदेन्दरक्षाकुरम् सर्वप्रोतकपालशुद्धिसकलं व्याकेन्द्रसंच्छेदनम् वन्दे दक्षिणमेश्वरस्य कुटिलं भ्रूभङ्गरौद्रं मुखम्। ओम नमो भगवते रुद्राय नमो दक्षिणमुखाय नमः। ओम शिं सत्योजातं प्रपद्यामि सत्योजाताय वै नमो नमः। भवे भवेनादि भवे भवस्वमां भगवताय नमः। नानेयाचलमिन्दुकुन्दधवलं गोक्षीरपेण प्रभम् भस्माभ्यग्नमनङ्गदेहधवनज्वालावलीलोचनम्
ब्रह्मेन्द्रादिमरुद्गणैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थानोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय ॐ पश्चिममुखाय नमः भ्रूविक्षेपकटाक्षवीक्षणरसत्संसक्तगन्धोत्पलम् स्निग्धं बिम्बफलादरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वां ॐ उत्तरमुखाय नमः ॐ यं ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां तस्मादुत्तममत्वमक्षरमिदं ध्येयं सदा योगिभिः ओंकारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं शान्तं पञ्चममेश्वरस्य वदनं खव्याप्तितेजोमयम् ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पादु दक्षिणे पादु शङ्करः पश्चिमे पादु विश्वेशः नीलकण्ठस्ततोत्तरे ऐशान्यां पातु मेश्वर्यः आग्नेयां पातु धीमतिः नैऋत्यां पातु मे रुद्रः वायव्यां नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अथरायां महेश्वरः एताभ्यो दशदिभ्यस्तु सर्वतः पातु शङ्करः नारुद्रोत्रमर्चयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिभ्या आख्यास्यामः याते रुद्रशिवातनोरघोराकाशिनी शिखायै नमः अस्मिन् महत्यद्भवेदरिक्षे भाधे तेषां सहस्रयोजने वदन्माय जन्मसे शिरसे नमः सहस्राणि सहस्रशोले रुद्राजभोग्या तेषां सहस्रयोजने वदन्माय जन्मसे ललाटाय नमः दशरन्तरेक्ष सद्धोतावेति शतदिशद्दुराणसत् निषत्तरशतसत्यो शतब्जागोजारजारत्रजारतं बृहद् मध्याय नमः यजामहे सुगन्धिं पश्चिमवर्धनम् उर्वायुकविवर्धनात् मृत्योर्मुक्षीयमामृतात् नाभ्यां नमः नमस्त्याय नमः कार्याय दीप्याय नमः सूर्याय सदस्याय नमो आद्याय वैकुण्ठाय च कर्णाभ्यां नमः मानस्तु सुकेतये मानाय मानवकोशमानो श्वेतवेषः वीरान्नानात्रभावितो वीरहष्टं नमसारिणे मते नासवायै नमः सहस्राय शिवे शिवे निषेधकल्याणां नाशिवोनस्य मनाभवा हाय नमः नीलग्रीवार्षिधिकण्ठाः शर्वाः तेषां सहस्रयोजने वदन्माय जन्मसे हाय नमः नीलग्रीवार्षिधिकण्ठाः नवमुद्राश्रिताः तेषां सहस्रयोजने वदन्माय जन्मसे हाय नमः नमस्ते स्वायुधाय नाथाय कृष्णवे भवाभ्यां नमो भवाभ्यां बाहुभ्यां नमः या ते नमस्ते भगवते नमः तयास्मान् विश्वतस्मयश्मया परिभुजा बाहुभ्यां नमः प्रजरदृशिकान्तो निषङ्गिरः यदेदानन्दश्च भूयां सत्सविचो रुद्रादिकस्ते तीर्थानि प्रचलन्ति सुकालं त्वमि शक्तिनः तेषां सहस्रयोजने वदन्माय जन्मसि हस्ताभ्यां नमः सद्योजातं प्रपद्याय सद्योजाताय वै नमो नमः भवे भवेनाति भवे भवस्मात् भवद्भवाय नमः पुष्टाभ्यां नमः देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः
नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरोधेभ्यो विश्वरूपेभ्यश्च वो नमो नमोभ्यः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो विकारेभ्यश्च वो नमो नमः कारेभ्यश्च कक्षाभ्यां नमः नमो बाहवे हिरण्यबाहवे सेनान्ये ईशान्यपदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां नमः पार्श्वाभ्यां नमः विजयनाशयवानरामुदा अनेशन्नस्य शवावरस्य निषङ्गतिः जठराय नमः हिरण्यगर्भस्य वर्तताग्रे भूतस्य जातपतिरेकासीत् सदा दानपृथिवीन्द्रमुदेवां तस्मै देवाय हविषाविधेम हिरण्याभ्यै नमः नीडुष्टमशिवतमशिवो नः सुमनाभव परमे वृक्षाय हिरण्यदाय कृत्यङ्कसानाथविनाथं विप्रदायहे कट्यै नमः ये ये भूतानामभ्युदयाभिषासक्तपत्निनः तेषां सहस्रयोजने वधन्वाय तन्मसि भूत्याय नमः ये अमौपस्पृश्य ये अन्येषु विद्यन्ति पात्रेषु प्रतोजनाय तेषां सहस्रयोजने वधन्वाय तन्मसि अन्नाभ्यां नमः अपौपस्पृश्य शशिराजवेदाः अक्षरं परमं पदं वेदानागुं शिरोत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्वरो अपानाय नमः अपौपस्पृश्य मानो महात्ममुदमानोऽध्वरं मानोक्षन्तमुदमानोक्षितं मानो महेर्विजन्मोदमानं प्रियामानस्तन्वोद्धरीशः पूर्वभ्यां नमः एष ते तञ्जुषस्वतेनावसेन भदो मूजभदो दीप्यवततसम्भासनस्कृत् दण्डापिनाकहस्तकृत्तिवासाः जानुभ्यां नमः सगं सृष्टजित्सो बाहुषभ्यो तदन्वाप्रेगाभिरस्ताः बृहस्पते परिणीयारथेन रक्षोहान् प्राहुम् अपवादमानः जङ्घाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वोऽप्येष रुद्रस्तस्मै रुद्राय नमोऽस्तु ऊर्ध्वाभ्यां नमः ये पथां परिरक्षय हृदाय विदः एषां सहस्रयोजने वधन्वाय तन्मसि पादाभ्यां नमः भक्ता प्रथमो दैव्याभिषक् अहेयश्च शर्माद्यं भयं शर्माश्चयापधान्यः कवचाय नमः नमो वीरे च कवचे च नमः शूराय च श्वसेनाय च उपकवचाय नमः नमो अस्त्रीग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो अन्तेभ्यो नमः तृतीयनेत्राय नमः रमं च धन्वनस्त्वमुपयोगाग्नि योगभ्याम् याश्च देहस्त्रैलोपराता भगवो अस्त्राय वठो य एतावन्तश्च भूयामुन्तश्च दिशो रुद्राभिजस्ते तेषां सहस्रयोजने वधन्वाय तन्मसि भक्तः ओम नमो भगवते रुद्राय नमस्कारस्य ओम मूर्धे नमः नमः नासिकाय नमः ओम ललाटाय नमः भम मुखाय नमः गम कंठाय नमः ओम हृदयाय नमः देव दक्षिणहस्ताय नमः रुम वामहस्ताय नमः द्राक्नाभ्ये नमः यम पादाभ्यां नमः अमोपस्पृश्य सद्योजातप्रवद्यां सद्यो दाताय वै नमो नमः भवे भवे नाति भवे भवस्कमां भवोद्भवाय नमः आधाभ्यां नमः अमोपस्पृश्य वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रवधनाय नमः सर्वभूतनमनाय नमो अनामनाय नमः पूर्वमध्यकाभ्यां नमः अघोरे घोरेभ्यः घोरेभ्यः
तस्य आत्मा ऋषिः परमात्मा देवता अव्यक्त गायत्री छन्दः हंसमन्त्र प्रसाद सिद्ध्यर्थे हंसमन्त्र जपे योगः हंसाम् अंगुष्ठाभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसूं कद्यलाभ्यां नमः हंसैं अनामिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसः करतलकरपृष्ठाभ्यां नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसूं शिखायै वशतु हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषतु हंसः अस्त्राय फट् बोद्धवस्वरोपतिदिग्बन्धः ध्यानं कामस्तं गगनादिशून्यं चिद्रूपदीपं दिविरामहारं पश्यामि ते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपं देहो देवालयं प्रोक्तो देवो देवस्नातनः निर्माल्यं सोऽहं भावेन मोदेतो हंस हंस परण हंस सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसेति यो ब्रूयात् हंसो नाम सदाशिवः एवं व्यासविधिं कृत्वा ततः सम्पुटमारभेत् विमूर्ध्नोश्च पादयोर्दशदैहिकं बीजं मन्त्रं समुच्चार्य मन्त्रान्ते बीजमुच्चरेत् ॐ भूर्भुवः स्वः ॐ नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च प्राणानमिन्द्रवरिदानं ब्रह्मवे हवे सहभुक्षोरमिन्द्रं त्वेषक्रं पुरोहोतमिन्द्रस्वस्ति नो भगवानात्मिन्द्रः ॐ नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च ॐ पूर्वदिग्भागे ललाटस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः ॐ नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च कन्नो अग्निवरुणस्य विद्वान् देवस्य हेतो वयासुशीष्ठाः यजुष्टोवर्णितमशोषिता भविष्याद्वेषागुं सिप्रमुभ्यस्मतो ॐ नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे नेत्रयोस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः ॐ नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च पन्थामभयं कृणोतु यस्मिन् नक्षत्रे रमयेतिनाथः यस्मिन्नेनम् अभ्यसिञ्चन्ति देवाः तदस्य चित्रकं हविषाय जामः ॐ नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णयोस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः ॐ भं नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च ॐ असुन्मन्त्रयजमानमिच्छस्ते निःसेतां तस्य वस्यान्वेषे अन्यमस्मदित्य साधयितयागो देवी निर्वेदुभ्यमस्तु ॐ नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च ॐ नमो भगवते रुद्राय भं निरुदिग्भागे मुखस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः ॐ गं नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्त्राशास्ते जमानो हविद्भिः अहेणमानो वरुणे हवो द्योषकं समानाय प्रमोषीः ॐ नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च ॐ नमो भगवते रुद्राय पश्चिमदिग्भागे भारतोस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः ॐ नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च आनोनेभ्यः श्रुतेभ्यः सहस्रणीभिरुपनयज्ञं वायो अस्मिन् हविषिमालयस्य योगं स्वस्ति हस्तानः नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च नमो भगवते रुद्राय वं वायव्यदिग्भागे नासिकास्थाने रुद्राय नमः ॐ भूर्भुवः स्वः ॐ नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च मनस्तनोषि बिभ्रतः प्रजावन्तो श्रीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे जमयो भवे नमः शङ्कराय नमः शराय नमः शिवाय शिवतराय च ॐ नमो भगवते रुद्राय
तेभ्यो उत्तरविभागे जठरस्थाने रुद्राय नमः ओम भूर्भुवस्वः ओम रुं नमः शंभवे नमः शिवाय ईशान जगतस्तस्तु शस्पतिं धीं जन्मवसे होमहे वयम् ऊषानो यथा वेद सामसत्कृते रक्षिता वायुर्गन्धस्वस्तये नमः शंभवे नमः शिवाय नमो भगवते रुद्राय रुं ओम ऐशान्य विभागे नाभिस्थाने रुद्राय नमः ओम भूर्भुवस्वः ओम द्रां नमः शंभवे नमः शिवाय अस्मे रुद्रामेह नापर्परासो वृद्धः देवरभूतो सदोषाः यशंसते स्तुवते धाय वज्रैन्द्रज्येष्ठा अस्माकम् अपमृदेवाः नमः शंभवे नमः शिवाय ओम नमो भगवते रुद्राय ओम ओत्पदिभागे कीर्तिस्थाने रुद्राय नमः ओम भूर्भुवस्वः ओम यं नमः शंभवे नमः शिवाय नमस्काराय नमः शिवाय शिवराय च निवेशनी यच्छान शर्म नमः शंभवे नमः शिवाय नमस्काराय नमः शिवाय शिवराय च ओम नमो भगवते रुद्राय यम ओम अधो विभागे वायुस्थाने रुद्राय नमः प्रणवं याहुष्यमे शंभवे च ततः परं दिग्मन्त्रं शंभवे जातं बीजं प्रणवमुच्चरेत् चलनाटं नेत्रकर्णकौ मुखं च कण्ठबाहु च कृण्णाभिः जगतिस्तथा ऊरुजानोजं घपादौ षोडशाङ्गस्थलानि वै ॐ भूर्भुवस्वः ॐ नमः शंभवे नमः शिवाय नमस्काराय नमः शिवाय शिवराय च ॐ अं विभूतिप्रभावरोत्रेण निकेन पाहिमाग्नेऽपि प्रेमामायं सेः ॐ नमो भगवते रुद्राय ॐ शिखा
सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्ध ब्रह्मराक्षसे क्षयमदोत शाकिनी जाकिनी हाकिनी शत्रुसर्गसुरामद तस्करज्वराज्युभद्रवजो मघाताः सर्वे ज्वलन्तम् पश्यन्तु मां रक्षन्तु मम यजमानम् रक्षन्तु मनोज्योतिर्दशधाराजं विच्छिन्ने यज्ञं सविमन्दधातु बृहस्पतिस्तनुतां विमन्नो विश्वे देवाय हवादयन्ताम् गुह्याय नमः तस्मै सप्तमगं भवतः प्रत्यशुनात् स सप्तहोतो भवतु सप्तहोतो हवैनामैषः संवारेतं सप्तहोतकं सन्तम् सप्तहोतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै षष्ठकं भवतः प्रत्यशुनात् स षड्ढोतो भवतु षड्ढोतो हवैनामैषः संवारेतं षड्ढोतकं सन्तम् षड्ढोतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै पञ्चमगं भवतः प्रत्यशुनात् स पञ्चहोतो भवतु पञ्चहोतो हवैनामैषः तं वा एतं पञ्चहोतकं सन्तम् पञ्चहोतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै चतुर्थकं भवतः प्रत्यशुनात् स चतुर्होतो भवतु चतुर्होतो हवैनामैषः तं वा एतं चतुर्होतकं सन्तम् चतुर्होतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीत् त्वं यैर्वेदिष्टकं भूतः प्रत्यश्रोषीः वदीनानाख्यातार इति तस्मान्महैनातुश्चतुर्होतार इत्याचक्षते तस्माच्छुश्रोषः पुत्रानहं हृद्यतमः नेदिष्टो हृद्यतमः नेदिष्टो ब्रह्मणो भवति एवं वेद वेदं भूतं भुवनं भविष्यत् प्रतिगृहीतं मृतेन सर्वं येन इत्यस्तायते सन्तोहोत्या तन्नेम्नः शिवसङ्कल्पमस्तु येन कर्माणि प्रचलन्ति धीरायितो वाचामनसाजायन्ते यत् संविदं मनः सञ्चरन्ति प्राणस्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो इत्येषुण्वन्ति विदधेषु धीराः यदपूर्वं यक्षमन्तं जगानां तन्मे मनः शिवसङ्कल्पमस्तु यत् प्रज्ञानमृतते दोषतिश्च यद्योतिरन्तर्मृतं मृदासु यस्मान्नलते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु शारदिरश्वानि वयं विद्वामश्यान्मेणि युते पशुभिर्वाजिनीवान् कृष्णे यतजरण्यविष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् मृतस्सा वैलोकं जयस्मिन् प्रतिष्ठारचनाभावाः यस्मिद्युश्चत्तकं सर्वमोदं मृदानां तन्मे मनः शिवसङ्कल्पमस्तु यतत्र षष्ठं त्रिशतकं सुवीर्यं यज्ञस्य गुह्यं नवनामयं ममाय्यं दशपञ्चत्रिपुंशतं
शिवसङ्कल्पमस्तु वेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तद् सूर्यस्तदु चन्द्रमास्तन्नेमन शिवसङ्कल्पमस्तु येन द्योः पृथिवीजान्तरिक्षं जगे पर्वताः प्रतिशो दिशश्च तेनेदं जगद्व्याप्तं प्रधानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहरये च देवाय दिव्या आपोये सूर्यरश्मिः ते श्रोत्रे चक्षुषि सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यञ्जाप्रमेयं च व्यक्ताव्यक्तवनं जगत् सूक्ष्मात् सूक्ष्मतरं देवं तन्मे मनः शिवसङ्कल्पमस्तु एकादशशतं च सहस्रं चायुतं च वियुतं च प्रयुतं च अद्भुतं च निर्भुतं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्चपञ्चादशशतं सहस्रमयुगं च ते अग्निचित्रेष्टकास्तां शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेकं पुरुषं महान्तमादित्यवर्णं तव सत्परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्यैनं धैर्याः स्मरन्ति कवयो ब्रह्माण्डमेतद्वावृणतमिन्दं स्थावरन्ति कवन्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्पराश्चैव यत्परं यत्परात् परतो ज्ञानं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतो धीशं तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी लोक्यजुस्सामाधर्मैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रकृतः प्रणवश्रुतिः यः सर्वे सर्ववेदाश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ईश्वरः अकार्यो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु चन्दनेन ह्यायुषा च बलेन च हृदया वसुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्रिकुम्भकं यदा महेशनं निर्पुष्टिवर्धनम् उर्वारुकविबन्धनान् मृत्योर्मुक्षीणमामृताः तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र पूजन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासनाभिमदत्तिरिगं यदा नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरथ विश्वतोमुखो विश्वतो हस्तमुत विश्वतस्पादु सम्बाहुभ्यां नमति सम्पदत्रयेभ्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधेतु सर्वशास्त्रवजं विदुः इतिहासपुराणानां तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानो उच्छन्दमुतमानो उक्षितं मानोवधेर्निकरं मोदमातरं क्रियामाणस्तनुवो रुद्रवीर्यस्तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतन जैवानाय शमानो गोशमानोऽश्वे सवीर्षः वीरान्मानार्त्रभामितो वधेरमश्वन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु कृतकं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु तद्रुद्राय प्रदेशे मेढष्टमाय तप्यसे बोधेमशन्तमकं हृदे सर्वोऽख्ये रुद्रस्तस्मै रुद्राय नमोऽस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मज्ञानं प्रथमं पुरस्तात् विषेमतः सुरुचो वेन आवहां समुद्रिया उपमा अस्ति विष्टाः सदश्च योनिमसदश्च विपस्तन्मे मनः शिवसङ्कल्पमस्तु यप्राणतो निविशतो महित्वैकैत्रादाजगतो बभूव यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा परदा यस्य विश्व उपासते प्रशिशय्यस्य देवाः यस्य छायामृतयस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः
क्षरहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे स्थिताः श्रोत्रकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे वेदसि स्थिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे स्थिताः शरीरकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि लोमसंस्थिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले स्थितः बलकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि स्थितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यो स्थितः मन्यहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा आत्मनि स्थितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्महात्मा पुनरायुरागात् पुनः प्राणः पुनरभूतमागात् वैश्वानरो रश्मिभिर्वावधानः अन्तस्तिष्ठत्वमुदस्य गोपाः इति यदा लिङ्गमङ्गानि संदृश्य तेनं गन्धपुष्पाक्षरधूपदीपने वेदिताम्बूलैर्भ्यत्यात्मानं प्रत्याराधयेत् आराधितो मनुष्ये पुंसिद्धे देवासुरादिभिः आराधयो भक्त्या त्वां मानवः महेश्वर आत्माभन्तरयस्य विदश्वेश्वरे साकेतमद्भिः पादादिरे बलवद्रसुराजवैराय हि ब्रह्ममहाभ्याय शक्तो ईशानमावाहयामीत्यावाह्य विराजमानमपुषं सुजित्विदं चण्डनीतिमखण्डविक्रमं चिन्तयेन् मुनिशास्त्रयोगितं शङ्करसिद्धरितागजानुतं चन्द्रशेखरपुराणकीर्तनं नीलकण्ठरूपादेवं सम्भवं जन्मजन्मनि स्वामिन् सर्वधर्मभयावत्तु रामसागरं तावत्पम्पे भावयन्ते सन्निधिं कुरु देहो देवादिप्रो प्रोदीपो देवस्नानः निर्मायन्तो भावयन्ते हस्तेनाच्छाद्य कलशस्य मुखे विष्णुकण्ठेन प्रथमाश्रः मूले तत्रस्थो ब्रह्महत्यमात्मनास्ताः उक्षोषागरासत्ये सत्यचित्तभावनः आत्मानं संप्रोक्ष्य पूजा द्रव्याणि संप्रोक्ष्य पीठमध्ये
मल्लिकार्जुन स्वामी अभिषेचन समये एकवार रुद्राभिषेके विनियोगः ओम नमः शंभवे अग्निहोत्रात्मने अंकुशाभ्यां नमः मयो भवेत दर्शपूर्णमासात्मने तर्जनीभ्यां नमः नमः शंकराय च चातुर्मास्यात्मने मध्यमाभ्यां नमः मयस्कराय च निरूढसुबन्धात्मने अनामिकाभ्यां नमः नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः शिवतराय च सर्वकर्तात्मने करतलकरदुष्टाभ्यां नमः नमः शंभवे च अग्निहोत्रात्मने हृदयाय नमः मयो भवे च दर्शपूर्णमासात्मने शिरसे स्वाहा नमः शिवाय च चातुर्मास्यात्मने शिखायै वषट् मयस्कराय च निरूढसुबन्धात्मने कवचाय हुम् नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय भौषट् शिवतराय च सर्वकर्तात्मने हस्ताय वषट् भूर्भुवस्सोमिति ब्रह्मणः ज्ञानम् क्षेमश्च मे
सत्याय नमो भगवानाय च विष्णवे नमः किमते च प्रकृते नमः किरेभ्यो देवानागो गुणजेभ्यो नमः विक्षेणकेभ्यो नमः विचिन्त्येभ्यो नमः नमस्तेभ्यो नमः विभक्तेभ्यः कामे अन्धसत्पदे धन्नीललोहिता येषां पुरुषाणां येषां पशूनां महेन्द्र लोको येषां कीर्तनामवतु यावे रुद्रशातनो शमा विश्वाः वेषति शिवारुद्रस्य वेषते दयानो गुणदैवसे इमामो रुद्राय तपसे कवक्किने क्षेत्रीराय पवरामहे पतिं यथानश्रमसत्रिपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् नातुरम् मृणानो रुद्रोगनो वेष्टि क्षेत्रीराय नमसार्ये पते ऋच्छञ्चयोश्चमनराय ते विनातदस्याम तव रुद्रप्रणीतौ मानवहान्तमुतमानोद्भगं मानवक्षन्तमुतमानवक्षितम् मानवधे पितरं मोदमातरं प्रियामानस्करो रुद्रेशः मानस्तोके तनये मानवायुषमानो वोषमानोऽस्यैवेशः वीराङ्मानोत्प्रभामितावधेन विष्णन्तो नमसादिवे पते आरात्रे वाग्भगवतोषक्ते क्षेत्रीराय नमस्कृतेस्तु रक्षाति माजते अप्रोजाय शर्मे चक्रः स्तैश्वरन्नप्रसदय्यान्नभेमोहत्तमुद्रम् प्रणाजलित्रे रुद्रस्तानो अन्यन्ते अस्मन्योमन्तुसेनाः परेणो रुद्रस्य हेतुर्वृत्तवरित्रेशस्य दुर्मदयहायोः अवस्थयामनवध्यस्य श्वरीत्वत्वमाय तनयाय पुनया एषत्तमशोरस्तमनाभव परमेवशाय सन्दिलाय कृत्रिमसाहाजरविलाकमिलिभ्रलाय हि विकिरजविलाय नमस्ते अस्तु भगवः यास्ते सहस्रमो हेतयोऽन्यमस्मन्योऽन्तराः सहस्राणि सहस्रनामाहुवोऽस्तव हेतयः तासां ईशानो भगवः पराधीनां मुखाकृते सहस्राणि सहस्रशो ये रुद्राजभूम्याम् तेषां सहस्रयोदरे वधन्वानि धर्मसि अस्मिन् महत्यन्नवे परीक्षे भवाधि शीलग्रीवाश्रीकण्ठाः षट्पादः सर्वाङ्गदाः नीलग्रीवाश्रीकण्ठायुगं रुद्रावश्रिताः ये वृक्षैस्तस्मिन्निरानीलग्रीवाविलोहिताः ये भूतानामधिपतयो ऋषिकासक्तवपुषः ये वधामधिरक्षाय योगायुद्धः ये तीर्थायत्मदरञ्जस्वारन्तोनिधर्मिणः य एतावन्तश्चभूजागन्तश्चदिशो रुद्रावतस्थले वेदागं नहस्त्रयोदने वधन्वानि धन्वति
संजमे यस्तमे प्रियंतमे कामस्तमे कामस्तमे सोमरसस्तमे भद्रंतमे वस्यस्तमे यशस्तमे भगस्तमे द्रविणंतमे यंतातमे धत्तातमे क्षेमस्तमे प्रतिष्ठमे विश्वंतमे संमिच्छमे ज्ञात्रंतमे सोस्तमे पदोस्तमे सीरंतमे लयस्तवर्धंतमे इच्छमे दीनालस्तमे दीर्घायुष्मंतमे विक्रंतमे भयंतमे सुगंधमे शीलंतमे दोषातमे सुधिरंतमे ऊर्ध्वमे मोरदातमे वदस्तमे अस्तमे कृतंतमे मधुतमे सग्दिष्टमे सुवेदिष्टमे प्रतिष्ठमे वृष्टिष्टमे जयत्रंतमे त्रयिष्टमे रायष्टमे पंचमे पुष्टिष्टमे भुजमे प्रभुजमे बहुजमे भूयष्टमे पूर्णंचमे पूर्णधरंचमे भूयवाष्टमे नंचमे क्षुच्चमे प्रियष्टमे धाष्टमे वासाष्टमे लाष्टमे मुक्ताष्टमे खल्वाष्टमे गोधूमाष्टमे मधुराष्टमे प्रियंगाष्टमे नमस्तमे श्रावणाष्टमे विवाहाष्टमे अश्वाष्टमे मुक्तिकाष्टमे गिरिष्टमे पर्वताष्टमे जगदाष्टमे वनस्पतयष्टमे गम्यन्तमे शीलन्तमे सुवष्टमे शान्तमे रोहन्तमे कृष्णभावस्तमे वीरस्तमे कृष्णभद्रन्तमे रक्षभद्रन्तमे काम्यास्तमे वसवारण्यास्तयज्ञेन कल्पन्तान् विद्वन्तमे उत्तिष्ठमे भोजन्तमे भोजिष्ठमे वसतिष्ठमे कर्मणमे शक्तिष्ठमे अर्धष्टमे वस्तवैदिष्टमे गतिष्ठमे अग्निष्टमे इन्द्रष्टमे सोमष्टमे इन्द्रष्टमे सविताष्टमे इन्द्रष्टमे सरस्वतीष्टमे इन्द्रष्टमे इन्द्रष्टमे बृहस्पतिष्टमे इन्द्रष्टमे विष्णुष्टमे इन्द्रष्टमे श्रोणमे इन्द्रष्टमे वसुष्टमे इन्द्रष्टमे विश्वेष्टमे देवा पृथ्वीष्टमे इन्द्रष्टमे अंतरिक्षमे इन्द्रष्टमे ज्योष्टमे इन्द्रष्टमे ज्येष्ठमे इन्द्रष्टमे गोर्धाष्टमे इन्द्रष्टमे प्रजापतिष्टमे इन्द्रष्टमे अगुंसष्टमे रश्मिष्टमे नाभ्यष्टमे जनुष्टो वागुंसष्टमे ऐन्द्रवायवष्टमे मैत्रावरुणष्टमाश्वरष्टमे प्रतिप्रस्थानष्टमे शुक्लष्टमे मध्येतमाग्रयष्टमे वैश्वदेवष्टमे ध्रुवष्टमे वैश्वानष्टमग्रहाष्टमे निग्रहाष्टमे इन्द्राग्निष्टमे वैश्वदेवष्टमे तृतीयाष्टमे महेन्द्रष्टमे सावित्रष्टमे सारस्वतष्टमे भौष्टष्टमे पार्थेवष्टमे आर्योधनष्टमे इद्मष्टमे वैवष्टमे वेदिष्टमे दृश्याष्टमे त्रष्टमे यमसाष्टमे कावानष्टमे सर्वष्टमे परमाष्टमे जितमे त्रोलगदष्टमे वायुत्राष्टमे मोदभृष्टमानमनिष्टमे आभ्येध्वष्टमे आवित्तानष्टमे भाष्टमे दृष्टमे पुरोडाशाष्टमे पतसाष्टमे वृद्धष्टमे स्वगाकारष्टमे अग्निष्टमे धर्मष्टमे सूर्यष्टमे प्राणष्टमे सुवेदष्टमे पृथिवीष्टमे दिदिष्टमे दिदिष्टमे द्यौष्टमे शुक्वरीरण्यष्टमे यज्ञेन कल्पन्ताष्टमे सावतमे स्तोमष्टमे दीक्षाष्टमे नमष्टमे कृष्णमे प्रतञ्चमे होरात्र्योर्वृष्ट्याबृहद्रन्तरेचमे यज्ञेन कल्पेता गर्भाष्टमे वक्षाष्टमे त्रिविष्टमे त्रिवेदमे नित्याष्टमे नित्योहितमे पञ्चाष्टमे पञ्चालीतमे त्रिवत्सष्टमे त्रिवत्साष्टमे दुर्यमाष्टमे दुर्योहितमे अष्टमाष्टमे अष्टोहितमे वक्षाष्टमे
भक्त्यादिपुत्रेच्छामि देवाय परमात्मने बलप्रमथनाय नमः साक्षात् दीपं दर्शयामि दोपदीपानन्तरं सिद्धाचमनीयं समर्पयामि विश्वमेव
पुष्पाभ्यां परमौषधाभ्यां पंचाक्षरे पंजरनंदिताभ्यां प्रपंचदेवस्तु रवींद्र कुमार చాలా సంతోషం పుణ్యకంపతులకి